ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयं सप्तदशाध्यायं पठामः भगवद्गीतायाः। सप्तदशाध्यायः गतकक्षायाम् आरब्धः। प्रथमश्लोकः प्रथमद्वितीय श्लोकद्वयं पठितम् अस्माभिः। तत्र विषयः कः? श्रद्धात्रयं वर्तते इति श्रीकृष्णः उक्तवान्। श्रद्धात्रयम् इत्युक्ते सात्विकी श्रद्धा, राजसी श्रद्धा, तामसी श्रद्धा इति श्रद्धात्रयं वर्तते मनुष्येषु, सर्वेषु मनुष्येषु, सर्वेषु प्राणिषु इत्यपि। सर्वेषु प्राणिषु श्रद्धात्रयम् इत्युक्ते सर्वेषु प्राणिषु तिस्रः अपि श्रद्धाः भवन्ति इति न। तिस्रः श्रद्धाः अपि एकस्मिन्नेव मनुष्ये वर्तन्ते इति न। एक एकस्मिन् पुरुषे तामसी श्रद्धा भवति, अन्यस्मिन् पुरुषे राजसी श्रद्धा भवति इत्येवम्। एवं श्रद्धा भिन्ना भवति। श्रद्धा अत्र श्रद्धायाः प्रसक्तिः कथम् आगतम् इत्युक्ते पूर्वाध्याये ये शास्त्रविधिमुत्सृज्य इति उक्तम्। शास्त्रविधिं एते न जानन्ति। यथा आधुनिकाः बहवः, वयम् अस्मादृशाः बहवः शास्त्रविधिं न जानन्ति। यद्यपि यत्किञ्चित् वेदान्तस्य अध्ययनं कुर्वन्ति, श्रवणादिकं कुर्वन्ति, अत्र यूट्यूब् मध्ये भाषणानि बहूनि सन्ति इति कारणात् भाषणानि शृणुमः, तथापि शास्त्रं न जानीमः। शास्त्रम् इत्युक्ते यज्ञः कथम् आचरणीयः, अनुष्ठातव्यः, अथवा अन्यः कस्य अन्यत् किमपि अन्या कापि पूजा कथं करणीया, तत्र इति कर्तव्यता कीदृशी वर्तते इति शास्त्रे यदुक्तं तत् वयं न जानीमः। परन्तु यत्किञ्चित् या काचित् श्रद्धा वर्तते, एतादृशाः जनाः बहवः आधुनिककाले वर्तन्ते। यः कश्चित् अमेरिकायां वसति तथापि तस्य मनसि श्रद्धा वर्तते। अरे मम पिता एवं कुर्वन् आसीत्, मम पितामहः एवं कुर्वन् आसीत् इति वृद्धव्यवहारदर्शनम् इति वदन्ति। वृद्धव्यवहारदर्शनम् इत्युक्ते अस्माकं गृहे ये वृद्धाः आसन् तेषां व्यवहारस्य दर्शनेन अस्माकं मनसि काचित् संस्कारः भवति। कश्चित् संस्कारः भवति, काश्चित् वासनाः निर्मिताः भवन्ति। एवं श्रद्धा इति वर्तते, परन्तु शास्त्रं न जानीमः। अतः वृद्धव्यवहारस्य दर्शनेन अस्माकं मनसि श्रद्धा अर्थात् आस्तिक्य बुद्धिः जायते। एवं अनेन मार्गेण एव वयं यदि शमदमादीनि सम्पादयामः, शमादिषट्कं सम्पादयामः, अस्माकमपि ज्ञानाधिकारः भवति। केवलं केवलं शास्त्रज्ञानेन एव ज्ञानाधिकारः इति न। श्रद्धा भवति चेदपि, सात्विकी श्रद्धा भवति चेदपि वयं ज्ञानाधिकारं प्राप्तुं शक्नुमः। तदेव शङ्करानन्दव्याख्यायां वयं शृणुमः। तत्र यज्ञानन्त ज्ञानाधिकारः अनेन एव मार्गेण शमादिषट्कमपि सिद्ध्यति चेत् तेषामपि ज्ञानाधिकारः भवति। शनैः शनैः मोक्षाधिकारः अपि। ज्ञानाधिकारः यदा भवति तदा मोक्षाधिकारः अपि भवति इति अत्र वर्तते। समाजे बहवः जनाः अस्यां स्थितौ एव इदानीं सन्ति इति कारणात् अयम् अध्यायः अस्माकं अत्यन्तं मुख्यः अध्यायः। आधुनिककाले अत्यन्तं मुख्यः अध्यायः अयम् अध्यायः। इदानीम् अस्माभिः तृतीयश्लोकः इदानीं द्रष्टव्यः। तृतीयश्लोकः द्रष्टव्यः। त्रिविधा भवति श्रद्धा इति द्वितीयश्लोकः आसीत्, पठितमस्ति अस्माभिः। इदानीं तृतीयश्लोकः श्रोतव्यः। श्रीनिवासः कृपया पठतु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः।
सत्त्वानुरूप एक एव शब्दः सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत हे भारत इति सम्बोधनम् श्रद्धामयः श्रद्धामयः इति एकः शब्दः श्रद्धामयः अयं पुरुषः यो यो इत्युक्ते यः यच्छ्रद्धः इत्यपि समासशब्दः यच्छ्रद्धः सः एव सः इत्येवं यो यच्छ्रद्धः स एव सः इति अस्माकं श्रद्धा कथं भवति इत्युक्ते श्रद्धा कथम् उत्पद्यते मनुष्ये इति श्रीकृष्णः वदति सत्त्वानुरूपा भवति इति सत्त्वानुरूपा इत्युक्ते सत्त्वशब्दस्य अर्थः कः अत्र सत्त्वगुणः न स्वीकरणीयः सत्त्वगुणः रजोगुणः इति न स्वीकरणीयः अत्र सत्त्वम् इति शब्दस्य अन्तःकरणम् इत्यपि अर्थः वर्तते खलु सत्त्वम् इत्युक्ते शुद्धसत्त्वः इति वदामः इति शृणुमः ते ब्रह्मलोके शुद्धसत्त्वाः मुनयः शुद्धसत्त्वाः इति मन्त्रः वर्तते शुद्धसत्त्वाः इत्युक्ते शुद्धान्तःकरणाः जनाः इति शुद्धम् अन्तःकरणं येषां ते शुद्धान्तःकरणाः इति शुद्धम् अन्तःकरणं यस्य सः शुद्धान्तःकरणः एवमेव अत्र अत्र अस्मिन् सन्दर्भे सत्त्वम् इत्युक्ते अन्तःकरणमिति अन्तःकरणस्य अनुरूपा भवति अन्तःकरणं कथं निर्मीयते अन्तःकरणं नाम किम् अन्तःकरणं कथं निर्मितं भवति इत्युक्ते यदा मनुष्यः एकस्मात् देशात् एकस्मात् देहात् अन्यं देहं प्राप्नोति अस्माभिः पञ्चदशाध्याये एकः श्लोकः पठितः आसीत् सः श्लोकः शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः इति पञ्चदशाध्याये अष्टमश्लोकः पञ्चदशाध्याये अष्टमश्लोकः शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः एतत् सर्वमपि गृहीत्वा याति यथा गन्धानिव आशयात् इति श्लोकः वर्तते खलु सूक्ष्म यदा मनुष्यः म्रियते तदानीं किं भवति स्थूलदेहः अत्रैव भवति अत्रैव त्यक्तः भवति स्थूलदेहः अत्रैव त्यक्तः भवति सूक्ष्मशरीरमेव अन्यं देहं प्राप्नोति सूक्ष्मशरीरः इत्युक्ते तत्र किं भवति सूक्ष्मशरीरस्य अङ्गानि कानि इत्युक्ते प्राणशक्तिः इन्द्रियाणि दश इन्द्रियाणि अन्तःकरणं सर्वाणि मिलित्वा सूक्ष्मशरीरमिति वदामः एवं तदेव लिङ्गशरीरमित्यपि कथ्यते सूक्ष्मशरीरम् अथवा लिङ्गशरीरमिति कथ्यते तत् लिङ्गशरीरम् अथवा सूक्ष्मशरीरं कथम् अन्यद्देहं प्राप्नोति इत्युक्ते स्वकर्मानुसारेण अन्तःकरणं नाम किम् अन्तःकरणे अस्मिन् जन्मनि यानि यानि कर्माणि कृतानि तेषां कर्मणाम् अनुसारेण न केवलम् अस्मिन् जन्मनि कृतानि कर्माणि अपि तु पूर्व अनेकेषु जन्मसु अनेकेषु जन्मसु अनेकानि कर्माणि कृतानि खलु तेषां कर्मणां वासनाः भवन्ति वासनाः इत्युक्ते अन्तःकरणे किं डिस्पोजिशन्स् प्रीडिस्पोजिशन्स् इति वदामः सटल् इम्प्रेशन्स् प्रथमम् इति इम्प्रेशन्स् एव संस्काराः इत्युक्ते इम्प्रेशन्स् एव इम्प्रेशन्स् किं कुर्वन्ति अस्माकं कर्माणि अपि निर्दिशन्ति अस्माकं वासनानुसारेण एव कर्माणि कुर्मः तदेव प्रीडिस्पोजिशन् इति वदामः प्रीडिस्पोस् टु डू दिस् इति वदामः इति अस्माकं वासनानुसारेण एव वयं कर्माणि कुर्मः एताः वासनाः सर्वाः अपि तत्र अन्तःकरणे एव भवन्ति वासनाः सर्वे अपि अन्तःकरणे एव भवन्ति यदा अन्तःकरणम् अन्यं देहं प्राप्नोति तदानीं ताः वासनाः अपि तत्र प्रविशन्ति तासां वासनानाम् अनुसारेण मनुष्यः कर्माणि करोति एवम् अस्ति खलु तदेव वदति सत्त्वानुरूप अस्माकं वासनानाम् अनुरूपमेव वयं कर्माणि कुर्मः सत्त्वं कथं निर्मितमस्ति इत्युक्ते पूर्वस्मात् देहात् अत्र आगतम् अस्माकम् अन्तःकरणे याः वासनाः सन्ति तासां वासनानाम् अनुसारेण अथवा अनुरूपेण वयं कर्माणि कुर्मः तदेव श्रीकृष्णः वदति सत्त्वस्य अनुरूपाः अनुरूपा इत्युक्ते करेस्पाण्डिङ्ग् टु दट् इति अनुरूप श्रद्धा
एवं सत्त्वगुण अत्र अन्तःकरणे सात्विकवासनाः बहवः भवन्ति चेत् सात्विकी श्रद्धा भवति। अन्तःकरणे वास राजस्यः वासनाः भवन्ति चेत् किं भवति? तत्र राजसी श्रद्धा भवति। अन्तःकरणे तामस्यः वासनाः भवन्ति चेत् तामसी श्रद्धा भवति इत्येवं ज्ञातव्यम्। अन्तःकरणानुरूपा एव अस्माकं श्रद्धा भवति इति। सत्त्वानुरूप सर्वस्य सर्वस्य इत्युक्ते सर्वेषां प्राणिनां, न केवलं मनुष्याणाम् अपि तु जन्तूनामपि जन्तूनामपि वासनानुसारेण एव तेषां कर्माणि भवन्ति इति। एवं सत्त्वानुरूपा सर्वस्य श्रद्धा भवति। कुत्र पृष्ठतः शुनकानां भाषणं वयं शृणुमः, तेषां तेषां प्रवृत्तिः एवं भवति, तेषां प्रवृत्तिः एवमस्ति, तेषां वासनाः एवं सन्ति। श्रद्धा भवति भारत। श्रद्धा इति शब्दस्य अर्थं वयं जानीमः। श्रद्धा इत्युक्ते न केवलं गुरुवेदान्तवाक्येषु विश्वासः श्रद्धा इति, गुरुवेदान्तवाक्येषु विश्वासः श्रद्धा इति वाक्यं वर्तते, परन्तु अत्र न्यूट्रल् मीनिङ्ग् स्वीकरणीयम्। न्यूट्रल् इत्युक्ते डेडिकेटेड्, सिन्सियर्, एर्नेस्ट् पर्स्यूट् इत्येवं स्वीकरणीयम्। श्रद्धा इत्युक्ते एकस्मिन् एव विषये निष्ठा, एकस्मिन् एव विषये मनसः स्थापनं। कस्मात् कारणात् न्यूट्रल् मीनिङ्ग् इत्युक्ते दुर्जनाः अपि श्रद्धापूर्वकं यजन्ते, कर्माणि कुर्वन्ति। श्रद्धा इत्युक्ते तस्य श्रद्धायाः स्वरूपम् अन्यः भवति। यः कश्चित् सज्जनः यज्ञमाचरति, तपः आचरति, तस्य श्रद्धायाः स्वरूपम् अन्यः भवति। दुर्जनस्य श्रद्धाया भवति, तस्याः स्वरूपम् अन्यः भवति। अत एव श्रद्धा इति शब्दस्य केवलं डेडिकेटेड् पर्स्यूट् इत्येवं स्वीकरणीयं। श्रद्धा इति शब्दस्य आङ्ग्लभाषायां सम्यक् अनुवादं कर्तुं न शक्नुमः। नान् ट्रान्स्लेटबल्स् इति वदामः, संस्कृत नान् ट्रान्स्लेटबल्स् इति। सर्वासु भाषासु प्रायः सर्वासु भाषासु एतादृशाः शब्दाः भवन्ति, न केवलं संस्कृतभाषायाम् अपि तु सर्वासु भाषासु प्रायः एतादृशाः शब्दाः भवन्ति। अन्यभाषासु वक्तव्यं चेत् एक एव शब्दः समानार्थकः न भवति। शब्दद्वयं वा शब्दत्रयं वा स्वीकृत्य तस्य अर्थस्य तत्र प्रतिपादनं कर्तुं शक्नुमः। एवं अस्माकं श्रद्धा कथं भवति इत्युक्ते अस्माकं सत्त्वस्य अनुरूपमेव भवति इति। अनन्तरं च श्रद्धामयः अयं पुरुषः इत्युक्ते यमुद्दिश्य वयम् अयं पुरुषः इति वदामः खलु, अयं मनुष्यः इति। अत्र मनुष्याणामेव प्रसक्तिः, न तु शुनकानां वा अन्ये जन्तूनां वा। श्रद्धामयः अयं पुरुषः इत्युक्ते अत्र अस्मिन् सन्दर्भे अयं जीवः श्रद्धामयः। मयट् प्रत्ययं वयं जानीमः। श्रद्धामयः कश्चित् प्रदेशः जलमयः इति वदामः। जलमयः इत्युक्ते मयट् प्राचुर्यार्थे इति। प्राचुर्यार्थे मयट् इति प्रत्ययः प्राचुर्यं, जलस्य प्राचुर्यं वर्तते अत्र, जलप्रचुरः देशः इति। एवमेव श्रद्धामयः इत्युक्ते श्रद्धाप्रचुरः अयं मनुष्यः। दुर्जनः अपि, दुर्जनस्य मनसि अपि अन्तःकरणे अपि श्रद्धा वर्तते। वयं सिनेमा इत्यादि माध्यमेषु वयं पश्यामः, कश्चित् प्रपञ्चं सर्वमपि तत्र डामिनेट् कर्तुम् इच्छति, किमपि केमिकल् वेपन्स् इत्यादीनां निर्माणं करोति। यथा चैनादेशीयाः वुहान् ल्याब्स् इति ल्याब्स्, तस्य नाम वयं जानीमः। तत्र करोना वैरस् इत्यादिकस्य निर्माणं कृत्वा तत्र प्रपञ्चे सर्वत्र व्यापनीयमिति तेषां मतिः आसीत्। एवं दुर्जनाः अपि श्रद्धापूर्वकं कर्माणि कुर्वन्ति। एवं श्रद्धामयः अयं पुरुषः। मयट् प्रत्ययः, मयः अत्र प्राचुर्यार्थे। मयट् शब्दस्य विकारार्थे अपि वर्तते। अन्नमयशरीरः इति वदामः, अन्नमयकोशः इति। अन्नमयः इत्युक्ते प्राचुर्यमिति न, अन्नस्य विकारः इति। अन्नमयः कोशः इत्युक्ते अन्नस्य विकारः इति। एवमेव प्राणमयः, प्राणस्य विकारः इति। मनोमयः इत्येवम् अन्नमयः इत्युक्ते अन्नस्य विकारः इति स्वीकरणीयः। तत्र प्राचुर्यार्थे अत्र श्रद्धा वर्तते। यथा जलमयः इति वदामः तद्वत् श्रद्धामयः अयं पुरुषः। एवमेव मधुसूदनव्याख्यायाम् अन्नमयः यज्ञः इति उदाहरणं ददाति श्री अन्नमय मधुसूदनाचार्यः।
एवम् उदाहरणम् अन्नमयः यज्ञः इत्युक्ते अस्मिन् यज्ञे अन्नदानं बहु प्राचुर्येण आसीत् इति। अन्नदानं प्राचुर्येण आसीत्, बहवः जनाः आगत्य भोजनं स्वीकृतवन्तः इति। अन्नमयः अथवा दक्षिणामयः, भूरि दक्षिणां दत्तवन्तः इत्येवम्। तो श्रद्धामयोऽयं पुरुषः यो यत् श्रद्धः यच्छ्रद्धः इति तत्र या श्रद्धा यस्य सः, या श्रद्धा यस्य सः यच्छ्रद्धः इति। दट् इस् ए पर्सन इज व्हाट हिज श्रद्धा इज इति। ए पर्सन इज व्हाट हिज श्रद्धा इज, यो यच्छ्रद्धः स एव सः इत्युक्ते यस्य श्रद्धा यादृशी भवति तस्य व्यक्तित्वं, तस्य व्यक्तित्वम् इत्युक्ते तस्य पर्सनालिटी इति वदामः आङ्ग्लभाषायां, सोऽपि एवमेव भवति। यस्य मनुष्यस्य श्रद्धा यादृशी भवति तदनुरूपमेव तस्य पर्सनालिटी भवति। ए पर्सन इज व्हाट इज श्रद्धा इज इति। इत्येवं यो यच्छ्रद्धः, या श्रद्धा यस्य सा यश्रद्धः इति बहुव्रीहि समासः। या श्रद्धा यस्य भवति सः यच्छ्रद्धः स एव सः सात्विक्या श्रद्धया युक्तः। सात्विकः इति वदामः, तं पुरुषं सात्विकम् इति वदामः। सात्विकया श्रद्धया युक्तः चेत् सात्विकः इति वदामः। राजस्या श्रद्धया युक्तः चेत् राजसः इति वदामः। तामस्या श्रद्धया युक्तः चेत् तामसः इति वदामः। यादृशी श्रद्धा भवति तादृशं तस्य नाम भवति इत्येवम्। यो यच्छ्रद्धः स एव सः इति। अनन्तरश्लोकं पठतु श्रीनिवास। तत्र शरीरं यदवाप्नोति इति शब्दस्य इति श्लोकस्य विवरणं न कृतं मया। शरीरं यदवाप्नोति यच्चाप्युत्क्रामति ईश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् इति। वायुः यथा पुष्पम् एकस्मात् एकस्य पुष्पस्य उपरि वायुः यदा वहति पुष्पस्य गन्धं स्वीकृत्य अन्यत्र गच्छति, एवमेव लिङ्गशरीरमपि अस्माकम् अन्तःकरणं स्वीकृत्य अन्यत्र गच्छति। कथं देहप्राप्तिः इत्युक्ते अस्माकं कर्मणाम् अनुसारेण। ये जनाः रमणीयशरणाः रमणीयां योनिमापद्येरन्, कपूयशरणाः कपूयां योनिम् इत्यादि शब्दाः तत्र छान्दोग्योपनिषदि वर्तन्ते। वाक्यम् एवं वर्तते। रमणीयशरणाः इत्युक्ते येषाम् आचरणं, शरणाः इत्युक्ते येषाम् आचरणं रमणीयम्, अर्थात् धर्मबद्धमासीत्। ये धार्मिकाः आसन्, धर्मकर्माणि एव कृतवन्तः, ते उत्तमां योनिं प्राप्नुवन्ति। अर्थात् उत्तमं जन्म, योनि इत्युक्ते इति शब्दस्य अर्थः जन्म इति, उत्तमं जन्म प्राप्नुवन्ति। ये जनाः कपूयशरणाः निन्दनीयाः भवन्ति, निन्दितानि कर्माणि कुर्वन्ति, ते जनाः निन्दितं जन्म एव प्राप्नुवन्ति। एवमेव अस्माकं कर्मणाम् अनुसारेण एव जन्मप्राप्तिः भवति। अस्माकं वासनाः अपि एवमेव अनुवर्तन्ते, अस्माकं कर्माणि अपि एवमेव अनुवर्तन्ते। यदृच्छया प्रायः यदृच्छया न अस्माकं पूर्वकर्मणां शुभकर्माणि भवन्ति चेत् तेषाम् अनुसारेण कदाचित् गुरुणा सह उत्तमैः जनैः सह मेलनं भवति। तदानीं तस्य मनसि संस्काराः, उत्तमाः संस्काराः उत्पद्यन्ते। तावत्पर्यन्तम् एवमेव भवति। यदि यत्किञ्चित् पुण्यं कृतं चेत् कस्मिंश्चित् जन्मनि, तदानीं तत् पुण्यं कर्म इदानीं फलरूपेण उत्तमैः जनैः सह सम्पर्कं ददाति। एवम्। अनन्तरश्लोकं पठतु श्रीनिवास, चतुर्थश्लोकः। तथैव आचार्य। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। यजन्ते सात्विकाः देवान् यक्षरक्षांसि इति। यक्षरक्षांसि राजसाः। यक्षरक्षांसि इत्युक्ते यक्षान् रक्षांसि इति। यक्षः इति पुंलिङ्गशब्दः। रक्षसि रक्षांसि इति। रक्षांसि यक्षरक्षांसि राजसाः। प्रेतान् भूतगणान् इति द्वितीया बहुवचनं। भूतगणान् च अन्ये यजन्ते तामसाः जनाः। कीदृश मनुष्याणां कर्माणि दृष्ट्वा मनुष्यस्य स्वभावं ज्ञातुं शक्नुमः।
सर्वत्र तद् सः नियमः वर्तते। सर्वत्र सः नियमः वर्तते एव। मनुष्यस्य कर्माणि दृष्ट्वा तस्य तस्य स्वभावं वक्तुं शक्नुमः। एवमेव मनुष्यः यान् देवान् पूजयति तद्दृष्ट्वा सः सात्विकः वा राजसः वा तामसः वा इति वक्तुं शक्नुमः। तथा एव अस्माकं गुरुः तत्त्वविदानन्दमहाशयाः वदन्ति, टेल् मी युवर् गाड्, ऐ विल् टेल् यू वाट् यु आर् इति। टेल् मी युवर् गाड्, ऐ विल् टेल् यू वाट् यु आर् इति ते वदन्ति। एवमेव अत्र अस्मिन् श्लोके अपि वयं द्रष्टुं शक्नुमः, यजन्ते सात्विकाः देवान्। सात्विकाः जनाः कीदृशान् पूजयन्ति इत्युक्ते देवान् पूजयन्ति। देव इत्युक्ते सात्विकाः देवाः। तदनुरूपमेव तेषां वयं सामान्यतः अपि लोके किं कुर्मः, अस्माकं समानशीलैः सह, अस्माकं ये जनाः समानशीलाः भवन्ति तैः सह वयं मैत्रीं कुर्मः। अस्माकं शीलं यादृशं भवति, अस्माकं शीलानुसारेण समानशीलैः जनैः सह वयं मैत्रीं कुर्मः। यदि यः कश्चित् सात्विकः भवति चेत् सात्विकैः जनैः मैत्रीं करोति, यः कश्चित् राजसः भवति चेत् राजसैः जनैः मैत्रीं करोति, अन्यः कश्चित् तामसः चेत् दुष्टैः जनैः एव मैत्रीं करोति। एवमेव अत्रापि अस्माकं पूजा अपि एवमेव भवति। यजन्ते सात्विकाः देवान्। यजन्ते इत्युक्ते अत्र शास्त्रोक्तरीत्या न जानन्ति, शास्त्रोक्तरीत्या न जानन्ति, परन्तु अहमपि यज्ञं करिष्यामि इति इत्युक्त्वा यत्किञ्चित् येन केनापि प्रकारेण कर्तुं शक्नोमि इति केचित् जनाः तेषां भावना एवं वर्तते। परन्तु श्रद्धया युक्तः यः कश्चित् करोति चेत् सात्विक्या श्रद्धया, श्रद्धा अपि त्रिविधा खलु, सात्विक्या श्रद्धया यः कश्चित् एवं करोति चेत् यजन्ते, अत्र व्याख्यां पश्यामः चेत् किं शास्त्रीयविवेकहीनाः इति व्याख्यायां वर्तते। शास्त्रीयविवेकहीना, परन्तु स्वाभाविक्या श्रद्धया, शास्त्रीयविवेकः नास्ति, यज्ञः एवम् आचरणीयः, यज्ञस्य अङ्गानि एतानि सन्ति इति शास्त्रं न जानाति, तथापि श्रद्धया कर्तुमिच्छति। शास्त्रोक्तरीत्या यज्ञं कुर्वन्ति इति न स्वीकर्तव्यम्, अपि तु पूजयन्ति, अर्चयन्ति अथवा तीर्थयात्रां कुर्वन्ति, कश्चित् देवालयं गत्वा तत्र किमपि दक्षिणारूपेण ददाति अथवा किम् अन्नदानम् इत्यादिकं करोति। एवमेव सामान्यं तत्र अर्चकः यां पूजां करोति, पूजां कारयति अर्चकस्य साहाय्येन, एवं तस्य श्रद्धा भवति। ते कीदृशान् देवान् पूजन्ति, विष्णु पूजयन्ति, विष्णुः, रुद्रः, आदित्यः, गणेशः इत्यादीन् देवान्, सात्विकान् देवान् पूजयन्ति। एवं यजन्ते सात्विकान् देवान्, सात्विका देवान्, सात्विकाः जनाः देवान् पूजयन्ति। अन्ये राजसाः। राजसाः इत्युक्ते राजस्य श्रद्धया युक्ताः राजसाः इति। ते कीदृशान् जनान् पूजयन्ति, तत्र शङ्कराचार्याः वदन्ति, कुबेरादीन् निवृत्तिप्रभृतीन् इति ते लिखन्ति। शङ्कराचार्याणां भाष्यं पश्यामः चेत् सात्विकाः सत्यनिष्ठाः देवान्, शङ्कराचार्याणां भाष्ये उदाहरणं न दत्तम्, अन्यव्याख्यानेषु अस्ति। यजन्ते जनाः, मधुसूदनसरस्वती लिखति, स्वाभाविक्या श्रद्धया देवान् रुद्रादीन् सात्विकान् यजन्ते इति। ये च यक्षान् कुबेरादीन्, यक्षरक्षांसि या राजसाः इति, यक्षान् कुबेरादीन्, यक्षः इत्युक्ते कुबेर इत्यादयः यक्षाः सन्ति खलु, तेषां समीपे राक्षसाः अपि सन्ति। रक्षांसि च राक्षसान् निवृत्तिप्रभृतीन्, निवृत्ति इति कश्चित् राक्षसः, अत्र रावणादीनपि केचन जनाः पूजयन्ति वा न वा इति अहं न जानामि, परन्तु रक्षस् शब्दस्य रक्षां करोति इत्यपि अर्थः वर्तते। कुबेरस्य धनं ये ते राक्षसाः रक्षन्ति इति तत्र वयं कथासु शृणुमः। कुबेरस्य अनुचराः राक्षसाः सन्ति इति महाभारते इति वयं पठामः। महाभारते तत्र भीमः यदा पुष्पान् आनेतुं गन्धमादन पर्वतं गच्छति, तत्र कुबेरस्य तत्र कश्चित् कासारः वर्तते। तस्मिन् कासारे तस्मिन् जलाशये तत्र पुष्पाणि सन्ति।
तत्र रक्षकाः अनेके भवन्ति, ते राक्षसाः इति तत्र वर्णितमस्ति। तादृशाः राक्षसाः पूर्वस्मिन् काले प्रायः राक्षसानाम् उपासनमपि आसीत् इति भावनीयम्। पूर्वस्मिन् काले विविधाः उपासनाः खलु। देवान् केचन जनाः पूजयन्ति, अन्ये जनाः प्रेतान् पूजयन्ति, अन्ये जनाः श्मशानादि प्रदेशेषु स्थित्वा तत्र नग्नशवानाम् उपरि उपविश्य तत्रापि तत्र किमपि साधन मन्त्राणां साधनं कुर्वन्ति, अथवा पञ्चकपालानाम् उपरि उपविश्य तत्रापि किमपि साधनं कुर्वन्ति। एवं विविधाः प्रकाराः सन्ति खलु पूजाः। वाममार्गः दक्षिणमार्गः इति मार्गद्वयं वर्तते। दक्षिणमार्गः इत्युक्ते शास्त्रोक्तरीत्या यदि कर्माणि कुर्मः चेत् सः दक्षिणः मार्गः। वाममार्गः इत्युक्ते शार्ट्कट् इति। वाममार्ग इत्युक्ते स्वदेहस्य मांसदानम्, अथवा अन्येषां रक्तस्य हननम्, अन्येषां जनानां वा जन्तून् वा हननम्, एवं वामाचारः इति कथ्यते। मद्यमांसादि समर्पणं, मद्यमांस इत्यादीनि समर्पणम्, उच्छिष्टम् इत्युक्ते स्पिटिङ्ग् आन् दि ऐडल् इत्यादिकमपि केचन जनाः कुर्वन्ति। वामाचारः इति कथ्यते, अथवा कौलाचारः इत्यपि कथ्यते। कौलाचारः इत्युक्ते कुलार्णवतन्त्रम् इति एकं पुस्तकं वर्तते। कुलार्णवतन्त्रम् इति तत्र तन्त्रशास्त्राणि अनेकानि विविधानि तन्त्रशास्त्राणि सन्ति। बहवः जनाः तेषां तेषां श्रद्धायाः अनुसारेण पूजां कुर्वन्ति स्म। पूर्वस्मिन् काले ब्राह्मणाः एकत्र यज्ञादीन् कुर्वन्ति स्म। ब्राह्मणेष्वपि यदि अधमाः ब्राह्मणाः आसन् चेत् ते ब्राह्मणाः अपि कौलाचारमार्गम् आचरितवन्तः। एवं भवन्ति। ब्राह्मणे सर्वत्र यज्ञादीनेव अकुर्वन् इति न वक्तुं शक्नुमः। ब्राह्मणेषु अपि कौलमार्गानुसारिणः केचन सन्ति। अहमपि दृष्टवान् तादृशान् जनान् अहं जानामि। एवं जनाः श्रद्धानुसारेण एवं कुर्वन्ति। यक्षरक्षांसि यक्षरक्षो गन्धर्वकिन्नराः इति राक्षसाः अपि डेमिगाड्स् इति इत्यस्मिन् कोटौ आगच्छन्ति। डेमिगाड्स् इति डेफिनेशन् मध्ये एव राक्षसाः अपि आगच्छन्ति। यक्षरक्षांसि राजसाः, यक्षरक्षांसि इति द्वितीय बहुवचनं। यक्षरक्षांसि यक्षान् रक्षांसि च इति, यक्षान् रक्षांसि च राजसाः पूजयन्ति। यजन्ते इत्युक्ते पूजयन्ति इति, पूजयन्ति। एवमेव तामसा जनाः कथं कान् पूजयन्ति? तामसाः जनाः प्रेतान् भूतगणांश्च। अन्ये तामसाः के कं पूजयन्ति इत्युक्ते प्रेतान्। अत्र प्रेतशब्दस्य अत्र व्याख्यां यदि वयं पश्यामः चेत् प्रेतः तत्र कश्चिदेव शङ्कराचार्य प्रेतान् प्रेतशब्दस्यापि शङ्कराचार्याणां वाक्यं न वर्तते। तत्र मधुसूदनसरस्वत्याः व्याख्यायाम् एवं लिखन्ति, प्रेतान् विप्रादयः स्वधर्मात् प्रच्युताः। विप्रादयः ब्राह्मणाः क्षत्रियाः इत्यादयः। विप्र आदयः इत्युक्ते ब्राह्मणाः क्षत्रियाः इत्यादयः। स्वधर्मात् प्रच्युताः। स्वधर्मात् प्रच्युताः इत्युक्ते स्वधर्माचरणं न कुर्वन्ति इति। स्वधर्माचरणं न कुर्वन्ति ते देहपाताद् ऊर्ध्वं, देहपातस्य अनन्तरम् इत्युक्ते मरणानन्तरं वायवीयं देहम् आपन्नाः। They get a sort of aerial body, air, vayaviyam ityukte, that is just vayu only will be there. Vayu means air, only air body, not aerial. Yeah, aerial ati इत्यपि वक्तुं शक्नुमः इति मन्ये। air body, vayaviyam शरीरम् अपन्नाः। उल्कामुख कटपूतनादिसंज्ञाः तासां नामानि प्रेताः भवन्ति इति। प्रेताः इत्युक्ते ये जनाः स्व धर्मं न अनुतिष्ठन्ति ते मरणानन्तरं प्रेताः भवन्ति। वायुदेहम् एर् बाडीस् प्राप्नुवन्ति, सर्वान् अन्यान् अपि पीडयन्ति इत्येवं प्रेतान्। परन्तु ते अपि तान् अपि केचन जनाः पूजयन्ति। कस्मात् कारणात् इत्युक्ते ते अपि प्रसन्नाः भूत्वा किमपि शक्तिं, कामपि शक्तिं ददति।
उदाहरणतया क्षुद्रशक्तिः इति क्षुद्रशक्तिः मेजिक् ब्लाक् मेजिक् इति वदामः क्षुद्रशक्तिः इति क्षुद्रशक्ति इत्युक्ते क्षुद्रम् इत्युक्ते नीचम् नीचम् तत् संथिङ्ग् विच् इस् ब्लाक् मेजिक् संथिङ्ग् विच् इस् फार् दि डेट्रिमेण्ट् आफ् अदर्स् सो एवं तादृशी शक्तिः यदि यः कश्चित् इच्छति चेत् तादृशः जनः प्रेतान् भूतगणान् इति शब्दस्य शङ्कराचार्याः एवं लिखन्ति सप्तमातृकादींश्च इति सप्तमातृकाः इति वयं शृणुमः खलु सप्तमातृकाः चामुण्डा सप्तमातरः इति एकं वाक्यं वर्तते अमरकोशे सप्तमातृकाः इति काश्चन डेमिगाड्स् वर्तन्ते तान् एते तामसाः जनाः पूजयन्ति तत्र कश्चिदेव शङ्कराचार्याः एवं लिखन्ति तत्र कश्चिदेव सहस्रेषु मनुष्येषु कश्चिदेव देवपूजादिपरः बहवः इदानीन्तनकाले राक्षसस्य पूजां यः कश्चित् करोति वा न वा इति न जाने राहुकेतुपूजां कुर्वन्ति तत्र काళहस्ती इत्यादि प्रदेशेषु राहुकेतुपूजा इत्यपि कुर्वन्ति ते तौ राक्षसौ एव खलु राहुकेतुपूजां कुर्वन्ति नूतनतया आगता सा पूजा पूर्वस्मिन् काले न आसीत् इदानीन्तनकाले एव उत्पन्ना केचन चलनचित्रजनाः तत्र मद्रास्तः आगत्य तां पूजां स्थापितवन्तः व्यवस्थापितवन्तः इति एवं अन्ये जनाः राजसाः ज्ञेयाः ओके देवपूजादिपरः कश्चिदेव सहस्रेषु देवपूजादिपरः सत्त्वनिष्ठः भवति बाहुल्येन तु रजोनिष्ठाः तमोनिष्ठाश्चैव प्राणिनो भवन्ति बाहुल्येन इत्युक्ते बहवः जनाः बहवः जनाः रजोनिष्ठाः इत्युक्ते किं यक्षरक्षांसि पूजयन्ति केचन जनाः प्रेतान् भूतगणांश्च पूजयन्ति इति अस्माकं शीलं यथा भवति अस्माकं शीलस्य अनुसारेण यथा वयम् अस्माकं मित्राणि स्वीकुर्मः एवमेव अस्माकं देवान् अपि अस्माकं शीलस्य अस्माकं श्रद्धायाः अनुसारेण अस्माकं देवानामपि चयनं भवति इति अत्र विषयः अत्र अद्य श्लोकद्वयं जातम् अत्र स्थापयामः अद्य श्वः पुनः मिलिष्यामः एतावत्पर्यन्तं कश्चित् प्रश्नः वर्तते वा श्रीनिवास धन्यवादः आचार्य प्रश्नः नास्ति आचार्य अत्र अन्यः यत्किञ्चित् वर्तते वा इति पश्यामि मोक्षाधिकारः अत्र मुख्यः विषयः श्रद्धा इति कस्मात् कारणात् उक्तम् इत्युक्ते सर्वे अनेकेषां जनानां मनसि काचित् शङ्का भवति वयं शास्त्रं न जानीमः संस्कृतं न जानीमः कथम् अस्माकं मोक्षाधिकारः नास्ति वा मोक्षाधिकारः केवलं ये जनाः संस्कृतं जानन्ति ये जनाः वेदाध्ययनम् अकुर्वन् तेषामेव मोक्षाधिकारः एव वा इति प्रश्नाः मनुष्येषु वर्तन्ते एवं नास्ति इति आश्वासनं ददाति श्रीकृष्णः एवं शोकः मास्तु तव मनसि चिन्ता मास्तु शोकः मास्तु यदि त्वयि सात्विकी श्रद्धा यदि तव अंतःकरणं शुद्धं चेत् यदि तव अंतःकरणे सात्विकी श्रद्धा अस्ति चेत् यदि श्रद्धायाः अनुरूपेण त्वं शमदमादीन् सम्पादयसि चेत् त्वमपि तस्य ज्ञानाधिकारी भविष्यति इति तवापि ज्ञानाधिकारः भवति ज्ञाननिष्ठायां प्रवेशानन्तरं शनैः मोक्षाधिकारः अपि भवति इति आश्वासनं ददाति अस्मिन् अध्याये श्रीकृष्णः अयमेव अस्य अध्यायस्य मुख्यविषयः इति अत्र विरमामः हरिः ओम् तत्सत्